हरि ओम ओम श्री परमात्मने नमः। अदध्यानं पार्थाय प्रतिबोधिताम् भगवता नारायणेन स्वयं व्यासेन कृतिताम् पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बत्वामनुसन्ततामी भगवद्गीते भवद्वेषिणीम् नमोस्तु देव्यासविशालबुद्धे पुल्लारविन्दायदपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय अग्नेत्रवेत्रैकपाणये ज्ञानमुत्राय कृष्णाय गीतामृततुहे नमः। वसुते वसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं भीष्मद्रोणतडाजयद्रदजला गान्धारनीलोद्बला शल्यग्राहवदीकृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविगर्णघोरमकरा दुर्योधनावर्धिनी श्रोत्तीर्णागलुपाण्डवैरननदी कैवर्तकेशवः पाराशर्यवसश्रो सरोजममलं गीतार्गन्थोत्कडं नानाख्यानखकेसरं हरिकथासम्बोधनावोदितं लोके सञ्जनन् षट्पथैरघरघ रघरघः पेपीयमानं मुदा भूत्याद्भारतपङ्कजं कलिमलध्रं प्रध्वंसि नश्रेयसे मूकं करोति वाचालं पङ्कुल्लङ्कयदे गिरिं यत्कृपातमहौ वन्दे परमानन्दमाधवं गीताशास्त्रमिदं पुण्यं यः पठेत् प्रतयः पुमान् विष्णोः पदमवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलशीलस्य प्राणायामपरस्य च नैव सन्ति सन्धिः पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसां जलस्नानं तिते दिने सकृद्गीतांपशिष्यानं संसारमलनाशनं गीतासुहितागर्तव्या किमन्दैशास्त्रविस्त्रैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिःश्रुता भारतामृतसर्वस्वं विष्णोर्वक्राद्विनिःसृतं गीताघङ्कोतगं भीत्वा पुनर्जन्मन विद्यते सर्वोपनिषतो गावः दोक्था गोपालनन्दनः पार्थो वत्सुधीर्भोक्ता दुःखं गीतामृतं महत् एकं शास्त्रं देवकीपुत्रगीतम् एको देवो देवकीपुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य ते देवस्य सेवा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वातारं ककनसदृशं मेकवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिभृत्यानगम्यं वन्दे विष्णुं भवभयगरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्र रुद्रमरुदः
तुन्वन्दि दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः कायन्तीयं सामगाः ध्यानावस्थितदक्कतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुषुरासुरगणाः देवाय तस्मै नमः। हरि ओम्।